ओं नमो वेंकटेशाय। आध्यात्मिक विशेषाणां कृते स्वागतम्। आदौ प्रधानांशाः। तिरुपति पुण्यक्षेत्रे परिसमाप्तः पेरियाळ्वार नक्षत्रोत्सवः। गरुडवाहनमधिरुह्य गोविन्दराजस्वामिनः विहारः। गोदावरी महापुष्करार्थं सिद्धताः। जनपदाधिकारिणा स्नानघट्टानां परिशीलनम्। पवित्र गोदावरी तटेषु स्नानघट्टानां निर्माणं। पुष्कर सिद्धता विषये विशेष व्याख्यानम्। तिरुपति पुण्यक्षेत्रे श्री पेरियाळ्वार महाभागानां तिरुनक्षत्र महोत्सवः महता वैभवेन सुसम्पन्नः। उत्सवस्य दशमे दिने शनिवासरे सायंकाले श्री गोविन्दराजस्वामिनः आलये भगवतः गरुडवाहन सेवां पेरियाळ्वार वर्यस्य गजवाहन सेवां च निर्वर्तितवन्तः। अस्मिन् कार्यक्रमे भक्ताः सोत्साहं भागमगृह्णन्। కొలువై ఉన్నాడు వీడే గోవిందరాజు, కొలువై ఉన్నాడు వీడే గోవిందరాజు, కొల కొల నేగి వచ్చే గోవిందరాజు, కొలువై ఉన్నాడు వీడే గోవిందరాజు, కొల కొల నేగి వచ్చే గోవిందరాజు, కొలువై ఉన్నాడు వీడే గోవిందరాజు। గొడుగుల నీడల గోవిందరాజు, గుడిగొన్న పడగేల గోవిందరాజు, గొడుగుల నీడల గోవిందరా। गोदावरी नद्याः महापुष्करोत्सवः समीपे एव आगमिष्यति। एतदर्थं पश्चिम गोदावरी जनपदस्य कलेक्टर श्री काटमनेनि भास्कर वर्यः अधिकारिभिः सह सिद्धतायाः परिशीलनम् अकरोत्। शनिवासरे कोवूरु ग्रामे विविध स्नानघट्टानां पर्यटनम् अकरोत्। कोवूरु मध्ये विद्यमाने भक्ताञ्जनेय घाट समीपे परिशीलन कार्यक्रमम् अकरोत्। तथैव कृष्ण चैतन्य घाट समीपे अपि विविध निर्माण कार्यक्रमाणां च परिशीलनम् अधिकारिभिः सह अकरोत्। ततः परं गोष्पादतीर्थस्य समीपे कलेक्टर वर्यः निर्माण कार्यक्रमाणां परिशीलनमपि अकरोत्। अत्र अधिकसंख्याकाः भक्ताः आगमिष्यन्तीति एतेभ्यः सर्वेभ्यः अपि सर्वविध व्यवस्थाः परिकल्पनीयाः इति अस्मिन् सन्दर्भे अधिकारिभ्यः सूचनाम् अकरोत्। तमिळुनाडु राज्यस्य तिरुत्तणी समीपे विद्यमाने कनकम्म सत्रे विद्यमाने पुरातने श्री कलि वेंकटेश पेरुमाळ आलये वार्षिकोत्सवः ध्वजारोहणेन समारब्धः। अस्मिन् सन्दर्भे ध्वजस्तम्भस्य समीपे यागशालां निर्माय यागादिकं निर्वर्तितवन्तः। ततः परं ध्वजारोहण कार्यक्रमः सुसम्पन्नः। श्रीदेवी भूदेवी सहितस्य श्री वेंकटेश्वरस्य उत्सवमूर्तिं रमणीयतया अलङ्कृत्य विविध वाद्य पुरस्सरं रथवीथिका विहारम् अकारयन्। भक्ताः एतेषु कार्यक्रमेषु भक्त्या भागमगृह्णन्। निजामाबाद नगरे विद्यमाने श्रृंगेरी शंकर मठस्य श्री ललितादेव्याश्रमे पुरुषोत्तम मासं पुरस्कृत्य चण्डीयागं निर्वहन्। अस्मिन् सन्दर्भे आलयस्य प्रधान देवतायाः ललिता परमेश्वर्याः सुप्रभात सेवादिकं निर्वर्तितवन्तः। ततः परम् अभिषेक कार्यक्रमः सम्पन्नः। ततः परं मंगलनीराजनं समर्पितवन्तः। अधिकसंख्याकाः भक्ताः देव्याः दिव्यदर्शनम् अवाप्नुवन्।
सर्वपापविनाशिन्याः गोदावरी नद्याः महापुष्करोत्सवः भविष्यति। अस्मिन् क्रमे गोदावरी नदीतीरे विद्यमानानां विविध पुण्यस्नानघट्टानाम् आधुनीकरणप्रक्रिया प्रचलति। एतेषां सर्वेषां विषये एकं विशेषकथनम्। महाराष्ट्रे समुत्पन्ना गोदावरी आन्ध्रप्रदेशस्य विविधस्थानान् पवित्रीकरोति। गोदावर्याः पुष्करोत्सवः समीपे आसन्नः। दक्षिणभारतस्य प्रसिद्धा गोदावरी नदी पुष्करार्थं संसिद्धा वर्तते। आन्ध्रप्रदेशस्य राजमहेन्द्रवरे पुष्करोत्सवः महता वैभवेन भविष्यति। जुलै 14 दिनाङ्कतः 25 दिनाङ्कपर्यन्तं पुष्करोत्सवः महता वैभवेन भविष्यति। एतदर्थं विविधस्थानेषु पुष्करस्नानघट्टानां निर्माणप्रक्रिया प्रचलति। राजमहेन्द्रवरनगरे तथैव उभय गोदावरी जनपदस्य विविधस्थानेषु 64,200 स्नानघट्टानां निर्माणप्रक्रिया प्रचलति। पूर्वगोदावरी जनपदस्य राजमहेन्द्रवर नगरे विद्यमाने 5 किलोमीटर परिमिते गोदावरी परिवाहक स्नानघट्टे विशेषतया निर्माणकार्यक्रमं प्रचलति। अत्र सुप्रसिद्ध कोटिलिंगालरेवु स्थाने अति प्राचीन स्नानघट्टः वर्तते। अत्र 1 किलोमीटर पर्यन्तं स्नानं कर्तुं सुव्यवस्थित व्यवस्था वर्तते। वाराणसी नगरस्य गंगा नदी तीरस्य अपेक्षया अत्रत्य स्नानघट्टः सुदीर्घतरः वर्तते। अस्मिन् स्नानघट्टे एकहोरा सन्दर्भे 70,000 जनाः पुण्यस्नानम् आचरितुं समर्थाः भवन्ति। एतदर्थम् अधिकारिणः विविधसिद्धताम् अपि कुर्वन्तः वर्तन्ते। प्रतिदिनम् अत्र 7 लाख जनाः पुण्यस्नानम् आचरेयुः इति अधिकारिणां चिन्तनम्। अत्र पुण्यस्नानानन्तरम् उमाकोटिलिङ्गेश्वरस्यापि दिव्यदर्शनं कर्तुमर्हन्ति। तथैव सीतारामस्य कनकदुर्गायाः अपि दर्शनम् अवश्यमेव भविष्यति। राजमहेन्द्रवरे विद्यमाने गौतमी घाट मुख्यातिथीनां कृते स्वागतं व्याहरिष्यति। अत्र सुलभतया मुख्यातिथयः पुष्करस्नानं कर्तुम् अर्हन्ति। एतदर्थमपि अधिकारिणः अत्र विशेषसिद्धतां कुर्वन्तः वर्तन्ते। अत्र गौतममहर्षेः श्री ओंकारेश्वरस्यापि दर्शनं भविष्यति। अत्र समीपे एव श्री व्यासाश्रमः, श्री रंगधाम, इस्कान् मन्दिराणि वर्तन्ते। जुलै 14 दिनाङ्कतः पुण्यगोदावर्याः पुष्करोत्सवः प्रारब्धः भविष्यति। एतदर्थम् आन्ध्रप्रदेश सर्वकारः नूतनतया सरस्वती घाट इति नाम्ना मुख्यातिथीनां पुष्करस्नान व्यवस्थां कुर्वत् अस्ति। अत्र भारतमातुः, तेलुगुदेव्याः तथैव गोदावरी मातुः विग्रहस्य आविष्करणम् अपि अकरोत्। अत्रैव समीपे सरस्वती देव्याः आलय निर्माण व्यवस्था अपि प्रचलति। राजमंड्री नगरस्य प्राचीन स्नानघट्टेषु पद्मावती घाट अन्यतमं भवति। अत्र विविध प्रान्तेभ्यः समागताः भक्ताः पितृभ्यः पिण्डप्रदानं कुर्वन्ति। एतदर्थमपि अत्र अस्मिन् सन्दर्भे सर्वविध व्यवस्थाः परिकल्प्यमानाः वर्तन्ते। गोदावरी नदीतीरे विद्यमाने राजमंड्री नगरे मार्कण्डेय तीर्थम् अत्यन्तं प्राचीनं वर्तते। अत्र भक्ताः पुण्यस्नानम् आचरन्ति। तथैव पितृभ्यः पिण्डप्रदानमपि कुर्वन्ति। अत्रैव समीपे उमा मार्कण्डेय स्वामिनः देवालयोऽपि वर्तते। नगरस्य सुप्रसिद्ध स्नानघट्टेषु विशेषस्नानघट्टः भवति पुष्करालरेवु। अत्र पुष्कर सन्दर्भे यात्रिकाः विशेषतया स्नानम् आचरन्ति। पुरातने अस्मिन् स्नानस्थाने
पुष्कर संदर्भे विविध स्थानेभ्यः आगताः लक्षशः भक्ताः स्नानम् आचरिष्यन्ति। जुलै प्रथमदिनाङ्कतः अत्र गोदावरी नद्यै नीराजन कार्यक्रमः भविष्यति। इदानीमेव विविध स्थानेभ्यः समागताः भक्ताः स्नानम् आचरन्तः वर्तन्ते। अत्र महिलानां सौविध्यार्थं विविध प्रकोष्ठानां निर्माणमपि कुर्वन्तः वर्तन्ते। रैलुमार्गस्य समीपे एव अत्र भक्ताः गोदावर्याः पुण्यस्नानम् आचरितुम् अवकाशं प्राप्नुवन्ति। राजमहेन्द्रवर नगरस्य विविध स्नानघट्टेषु प्रतिदिनं 12 लक्ष भक्ताः पुष्करस्नानम् आचरेयुः इति अधिकारिणः चिन्तनं कुर्वन्ति। एतदर्थं सर्वविधसिद्धताः प्रचलन्ति। काशी महाक्षेत्रे श्रीराम जानकी मंदिरे श्रीमद्भागवत सप्ताह कार्यक्रमः परिसमाप्तः। अस्मिन् सन्दर्भे सीतारामस्य चित्रपटस्य शोभायात्रां निर्वर्तितवन्तः। भक्ताः भगवतः दिव्यदर्शनम् अवाप्नुवन् कर्पूरमङ्गल नीराजनानि समर्पितवन्तः। चित्तूरु जनपदस्य टी पुत्तूरु ग्रामे विद्यमाने श्री कोदण्डरामस्वामिनः आलये ब्रह्मोत्सवः ध्वजारोहणेन समारब्धः। अस्मिन् सन्दर्भे सर्वालङ्कारभूषितः सीता लक्ष्मण हनुमत् सहितः कोदण्डरामः ध्वजस्तम्भस्य समीपे ध्वजारोहण कार्यक्रमे आसीत्। ततः परं ध्वजस्तम्भस्य समीपे विविधद्रव्यैः अभिषेकादिकं निर्वर्तितवन्तः। ध्वजारोहण कार्यक्रमं यथाविधि निर्वहन् राम दशरथ राम निज सत्य काम नमो नमो काकुत्स राम राम दशरथ राम निज सत्य काम नमो नमो काकुत्स राम राम दशरथ राम। करुणानिधि राम कौसल्यानंदन राम परम पुरुष सीतापति राम। करुणानिधि राम कौसल्यानंदन राम परम पुरुष सीतापति राम। ओंगोलु नगरस्य संतपेट प्रान्ते विद्यमाने श्री रामकृष्ण गोविंद नारायण मंदिरे श्री वेंकटेश्वर स्वामिने अभिषेकं निर्वर्तितवन्तः। पंचामृतैः विविधद्रव्यैश्च अर्चकाः मन्त्रपठनपूर्वकम् अभिषेकम् अकुर्वन् भक्ताः भक्तिश्रद्धाभ्यां भगवतः अभिषेकसेवां वीक्षितवन्तः। జలకమాడి ఉన్నాడు సర్వేశ్వరుడు నిగ్గుగలిగిన మంచి నల్ల కలువవలే జలకమాడి ఉన్నాడు సర్వేశ్వరుడు నిగ్గుగలిగిన మంచి నల్ల కలువవలే। कर्नाटक राज्यस्य बಳ್ಳಾರಿ नगरस्य सत्यनारायणपेट प्रान्ते विद्यमाने लक्ष्मी वेंकटेश्वर स्वामिनः आलये गरुड सेवा निर्वर्तिता। विशेषालंकारेण सह श्रीदेवी भूदेवी सहित वेंकटेश्वरः गरुडवाहनम् अधिरुह्य भक्तेभ्यः दर्शनम् अदात्। सर्वाभरणभूषितं श्री वेंकटेश्वरं वीक्ष्य भक्ताः कृतकृत्याः अभवन्। तथैव चन्द्रप्रभा वाहन सेवादि कार्यक्रमाश्च महता वैभवेन सुसम्पन्नाः। कर्नूलु नगरे विद्यमाने गोसंरक्षणशाला समीपे आषाढमासं पुरस्कृत्य महिलाः
विशेषपूजादिकं निर्वर्तितवत्यः। अस्मिन् सन्दर्भे सामूहिक कुङ्कुमार्चनां निर्वर्तितवत्यः। ललिता सहस्रनाम पारायणपूर्वकं भक्तिश्रद्धाभ्यां प्रवृत्तायां पूजायां महिलाः विशेषासक्त्या भागं गृहीतवत्यः। आदिलाबाद जनपदस्य गोदावरी पुष्कर स्नानघट्टानां सिद्धता विषये जिल्लायाः विशेषाधिकारी श्री अधर सिंहावर्यः परिशीलनम् अकरोत्। जनपदस्य मंचेरियाल, अलेक्सीपेटा, गूडें विविध प्रान्तेषु स्नानघट्टानां परिशीलनं विविधाधिकारिभिः सह अकरोत्। अस्मिन् कार्यक्रमे एमएलए श्री दिवाकर राव, मंचेरियाल आरडीओ तत्प्रभृतयः उपस्थिताः आसन्। आध्यात्मिक विशेषाणां समाप्तेः पूर्वं पुनरेकवारं प्रधानांशाः। तिरुपति पुण्यक्षेत्रे परिसमाप्तः पेरियाळ्वार नक्षत्रोत्सवः। गरुडवाहनमधिरुह्य गोविन्दराजस्वामिनः विहारः। गोदावरी महापुष्करार्थं सिद्धताः। जनपदाधिकारिणा स्नानघट्टानां परिशीलनम्। पवित्र गोदावरी तटेषु स्नानघट्टानां निर्माणं, पुष्कर सिद्धता विषये विशेष व्याख्यानम्। आध्यात्मिक विशेषाः एतावता समाप्ताः। पुनः अद्य मध्याह्ने प्रसार्यमाणे तेलुगु भाषायाः आध्यात्मिक विशेषे पुनर्मिलामः। ओम नमो वेंकटेशाय।